शिवभुजङ्गप्रयातस्तोत्रम् कृपासागराय शुकाव्यप्रदाय प्रणम्राखिलाभीष्टसन्धाय काय यतीन्द्रैरूपास्याङ्ग्रि पातु पातोरुहाय प्रबोधप्रभात्रे नमः शङ्कराय चिदानन्दरूपाय चिन्मुद्रिकोद्य त्वत्कारये शपर्यायरूपाय तुभ्यं मुदा गीयमानाय वेदोत्तमाङ्गैः श्रितानन्ददात्रे नमः शङ्कराय जटाचूडमध्ये पुराया सुराणां धुनीसाध्यकर्मदिरूपस्य शम्भो गले मल्लिका व्याजतस्ते, विपीताति मन्ये गुरो किं तथैव न केन्द्रुपबाधूतनम्राले अङ्कारवज्राय मदं स्मिताय महामोहपातो निधेर्बाडभाय प्रशान्ताय कुर्मो नमः शङ्कराय प्रणम्रां तरङ्गा च बोधप्रभात्रे दिवारात्रमव्या हतोस्राय कामं चपेशाय चित्राय लक्ष्मक्षभाव्यां विहीनाय कुर्मो नमः शङ्कराय प्रणम्रास्य पातो जमोदप्रदात्रे सदान्तस्तमस्तोमसंहारकर्त्रे रजन्यामही द्वप्रकाशाय कुर्मो ह्युपुवार्य पुष्णे नम शङ्कराय नतानां हृदज्ञानि पुल्लानि शीघ्रं करोम्याशु योगप्रदानेन नूनं प्रबोधाय चेतं सरोजानि दत्से प्रफुल्लानि किम्बो गुरो ब्रूहि प्रभादूतचन्द्रायुतायाखिलेष्ट प्रदायान्नतानां समूहाय शीघ्रं प्रतीपाय नम्रोदु दुःखाङ्गभक्ते मुदा सर्वदा स्यान्नमः शङ्कराय विनिष्कासितानीश बबोधा न तानां मनोभ्यो ह्यनन्याश्रयानि रजांसि प्रपन्नानि पदाम्बुजातं गुरो रक्तवस्त्राप देशाद्विभूर्षि मते वेदशीष्वाद्वसंप्रापकाय नतानां जनानां कृपाद्रैः कटाक्षैः तते पापबृन्दस्य शीघ्रं निहन्त्रे स्तिमातस्य कुर्मो नमः शङ्कराय सुपर्वोक्तिगन्धेन हीनाय तूर्णं पुरातोया किल ज्ञानदात्रे पहारस्य कर्त्रे पदाजं जम्रा नमशङ्कराय भवाम्बोधिमग्राज नां दुःखयुक्तान् जवादुदिदीर्षु भवानित्यहोऽहं विदित्वा हि ते कीर्तिमन्यादृशाम्बो सुखं निर्विशङ्कं विन्यस्तयन्नः इति श्रीशङ्कराचार्यभुजङ्गप्रयातस्तोत्रम्